सर्वेभ्यो नमो नमः। मम नाम टीना माजी अस्ति। अद्य मेघदूत दिवसः अस्माभिः पालनीयः। तस्मिन् अवसरे अहम् मेघदूतस्य रचयिता कालिदासस्य विषये किञ्चित् वदामि। एतद्विषये त्रुटिः अस्ति चेत् क्षम्यताम्। कालिदासः संस्कृतभाषायाः श्रेष्ठतमः कविः अस्ति। को न जानाति कालिदासस्य नाम? न केवलं भारतवर्षे अपि तु समग्रे विश्वे कालिदासस्य जनप्रियताम् अस्ति। अयं महाकविः कविकुलशिरोमणिः कविसम्राटः इति नामेन अभिधीयते। यथा आंग्लसाहित्ये शेक्सपियरस्य स्थानं तथैव संस्कृतसाहित्ये महाकवेः कालिदासस्य स्थानम् अस्ति। यादृशः रसप्रवाहः कालिदासस्य काव्येषु विद्यते तादृशः अन्यत्र नास्ति। कालिदासेन त्रीणि नाटकानि मालविकाग्निमित्रं विक्रमोर्वशीयम् अभिज्ञानशकुन्तलं च, द्वे महाकाव्ये रघुवंशं कुमारसंभवं च, द्वे गीतिकाव्ये मेघदूतं ऋतुसंहारं च रचितानि। चरित्रचित्राणि कालिदासः अतीव पटुः अस्ति। कालिदासस्य लोकप्रियतायाः कारणं तस्य प्रसादगुणयुक्ता ललिता शैली अस्ति। कालिदासः महाराज विक्रमादित्यस्य सभाकवि आसीत्। अनुमीयते यत् तस्य जन्मभूमिः उज्जयिनी आसीत्। मेघदूते उज्जयिन्याः भव्यं वर्णनं विद्यते। कालिदासस्य कृतिषु कृत्रिमतायाः अभावः अस्ति। कालिदासस्य साहित्ये काव्यसौन्दर्यं रसनिरूपणं च सर्वत्र दृश्यते। कालिदासस्य उपमाप्रयोगः अपूर्वः अस्ति। अतः उक्तं च उपमा कालिदासस्य। अयं महाकविः संस्कृतसाहित्ये अद्वितीयं स्थानम् अलङ्करोति। तस्य विषये अहं यत् किमपि वदामि तत् सर्वं स्वल्पमेव। कालिदासं प्रणमामि मुहुर्मुहु। जयतु संस्कृतं, जयतु कालिदासं, जयतु मेघदूतं। नमो नमः।